श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरि ओम। ओम यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च भागधेयेनैवैनं प्रणजति सर्वाभिरेवैनं देवताभिरुद्धरति पर्याप्त्या अनन्तराजा च सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य चित्यै आप्नोति सर्वं जयति। पश्यति पुत्रं पश्यति पौत्रं प्रप्रजता पशुभिर्मिथुनैर्जायते यस्यैवं विदुषोऽग्निहोत्रं जुह्वति य उचैन देवं वेद शतमानं भवति शतायुः पुरुषः शतेन्द्रिये प्रतिष्ठति। धर्मस्य जयोस्तु अधर्मस्य नाशोस्तु प्राणिषु सद्भावनास्तु विश्वस्य कल्याणमस्तु लोकाः समस्ताः सुखिनो भवन्तु। श्री ऐश्वर्याम्बिका समेत श्री सुंदरेश्वर स्वामी भगवान की। हर नमः पार्वती पतये। हर हर महादेव। हर गोविंद।